ॐ ॐ सर्वे वै देवा देवीमुपतस्तुः कासित्वं महादेवीति सा ब्रवीत अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्माणि वेदित्वे अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहम् विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक् चाहम् अहं रुद्रेरि वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणावुभौ बिभर्मि अहम् इन्द्राग्नि अहम शिवनावुभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणुमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्रावये यजमानाय सुन्वते अहं राष्ट्री षड्गमणि वसुनां चिकितुषी प्रथमा यज्ञयानाम् अहं सुवे पितरमस्य मूर्धनं मम योनिर्स्वन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणता स्मतां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु तुष्टां दुर्गां देवीं शरणं प्रपद्या महेसुरान्याशयन्त्रे ते नमः देवीं वाचमजनयन्त देवस्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जं दुहाना धेनुर्वागस्मानुपसुष्टुतैतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्ष दुहितरं नमाम पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात् अदितिर्राजनिष्टदक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा कामो योनिः कमला वज्रपाणिर्गुहाः सा मातरिश्वाभमिन्द्रः पुनर्गुहा सकला मायया च पुरुश्चैषा विश्वमातादिविद्यो एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टवशवः सैषेकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवा सोमपा असोमपाश्च सैषा यातु धाना असुरा रक्षासि पिशाच यक्षाः सिद्धा सैषा सतो रजमांसि
सैषा ब्रह्म विष्णु रुद्र रूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रह नक्षत्र ज्योतिषी कला काष्ठादिकाल रूपिणी तामहं प्रणौमि नित्यम् पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां विहदीकारसंयुक्तं वीतिहोत्र समन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मा यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाग्माया ब्रह्मसुस्तस्मात् षष्ठं वक्रत्र समन्वितम् सूर्यो वामश्रोत्रबिन्दुसंयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्तः ततः विच्चेन वार्णकोर्णः स्यानमहदानन्ददायकः हन्तुर्पुण्डरीकमध्यस्थां प्रातः सूर्यः समप्रभां पाशाङ्कुशधरं धारां सौम्यां वरदावहस्तकाम् त्रिनेत्रां रक्तवसनां कामदुधां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्षा यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अतः एवोच्यते अज्ञेयानन्ता लक्षा जैका नैकेति मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकृतिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारन्वतारिणीम् इदमथर्वशीर्षं योधीते स पञ्चाथर्वशीर्ष जपफलमाप्नोति इदम् अथर्वशीर्षं ज्ञात्वा योर्चा स्थापयति शतलक्षं प्रभत्वापि सोचा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरुश्चर्या विधिः सुतः दशवारं पठेत यस्तु सद्य पापे प्रमुच्यते महादुर्गा नितरति महादेव्या प्रसादतः सायं धियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रकृतं पापं नाशयति सायं प्रातः प्रयुज्यानो अपो भवति निशीते तूर्यसन्ध्यां जपत्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठां भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षतिर्यजत्राः स्थिरैरङ्गैस्तिष्ठुवानुशश्नुभिः यशेव देवति तं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः
स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः